स्टार्टेड रेकॉर्डिंग। अस्तु अस्तु तर्हि अहम् अत्र मम स्क्रीन् शेर् कुर्वन् अस्मि। दृश्यते चेत् दृश्यते वा इति सूचयतु। किमपि दृश्यते वा? डाक्युमेण्ट् दृश्यते। तर्हि अत्र अहं लिखामि, तेन यथा वैट् बोर्ड् उपरि वयं लिखामः कक्षायां, तथैव अत्रापि। उदाहरणार्थं प्रति अत्र एकः इति उदाहरणं द्रक्ष्यामः। किं भवति अत्र सन्धिं भूत्वा एतयो? तर्हि अत्र किं भवति, प्रथमे पदे प्रत् इत्यस्य अनन्तरम् इकारः अस्ति, द्वितीये पदे आरम्भे एकः अस्ति इति लिखामः चेत् एकः इति लिखितुं शक्नुमः, सत्यं खलु? तर्हि अत्र इकार एकार योजनेन अत्सन्धिविषयस्य अवसरः अत्र तत्र किमपि कार्यं भवति इति वयं जानीमः। अत्र कीदृशी सन्धि, कीदृशः सन्धिः एषः? इकारस्य स्थाने यकार, कः आदेशः? यकारः आदेशः भवति। स्पष्टं? तर्हि कः सन्धिः? यण् सन्धिः। एतत्तु वयं जानीमः, इकारस्य स्थाने। सूत्रं किम् अस्ति? इको यण् अचि, यणचि इति लिखितमस्ति। तस्य पदच्छेदं कृत्वा किं भवति? इकः स्थाने यण् अचि इति पदच्छेदं कृत्वा। तत्रापि यदि वयम् अन्यानि पदानि स्थापयामः स्पष्टता भवेत् इत्यर्थम् इकः स्थाने यण् आदेशः अचि परे इति वयं जानीमः। स्पष्टम्? अत्र इकः इत्यस्य पदस्य का विभक्तिः? षष्ठी विभक्तिः। यण् इत्यस्य सप्तमी विभक्ति। उत्तमं। तर्हि इकः षष्ठीविभक्त्यन्तं पदं किं सूचयति? इकः स्थाने। अत्र स्थाने इति लिखितमस्ति, किमर्थम्? इकः इत्यस्य षष्ठीविभक्तिः अस्ति इत्यस्मात्। तथैव यण् इत्यस्य प्रथमा विभक्तिः, तेन किं सूचितम् अत्र? आदेशः, आगमः, संज्ञा वा भवेत्। अचि इत्यस्य सप्तमी विभक्तिः किं सूचयति? युवि महोदय वदतु कृपया। अचि परे, अचि परे, तेन किं सूचितम्? कार्यं तु पूर्वे भवति। बहु उत्तमं। पूर्वकार्यं, सप्तमी विभक्तिः पूर्वकार्यं सूचयति। पूर्वकार्यम् इत्युक्ते किम्? अच् प्रत्याहारे ये वर्णाः सन्ति तेषु अन्यतमः कोऽपि एकः वर्णः अस्मिन् सन्धौ आगच्छेत्, सः वर्णः यः, तस्मात् पूर्वं कार्यम्। अत्र इ इत्यस्मात् अनन्तरम् एकारः, ईकारः तस्मात् अनन्तरम् एकारः, अस्यां दशायाम् एकारः इति अच् प्रत्याहारे। तर्हि तस्मात् पूर्वम् अव्यवहितवर्णः यः, तस्य स्थाने कार्यम्। अव्यवहित इत्युक्ते तत्र कोऽपि किमपि नास्ति मध्ये। एकार अस्ति, तस्मात् पूर्वम् इकार अस्ति, तस्य स्थाने। तर्हि इकारः अत्र भवति, अत्र तस्मात् पूर्वमपि कुत्रापि भवितुम् अर्हति खलु? यदि अत्र प्रति इत्यस्मिन् पदे तु इकारः अन्ते एव दृश्यते, किन्तु अन्यत् किमपि पदं भवितुम् अर्हति यत्र इकारः न तु पदस्य अन्ते किन्तु पदात् पूर्वमपि भवितुम् अर्हति पदे। तत्र प्रश्नः उदेति, कस्य इकारस्य स्थाने यकार आदेश? पदस्य अन्तिमस्य वा पदे कुत्रापि अन्यत्र इकारः भवितुम् अर्हति? तत्रापि अन्यानि सूत्राणि आगत्य वदति अव्यवहितपूर्वस्य इत्येव। तर्हि सः प्रायशः भिन्नविषयः। तर्हि अत्र किं भवति, अचि सप्तमी विभक्त्यन्तं पदं पूर्वकार्यं सूचयति, तेन तस्मात् पूर्वं यः इकारः तस्य स्थाने आदेश इत्यपि स्पष्टम्। स्पष्टम्?
तरी यण इत्यस्य आदेशः यण प्रत्याहारे ये वर्णाः तेषु इकारस्य सदृशतमः अन्तरतमः यः वर्णः तस्य आदेशः तस्य विषये अपि वयं दृष्टवन्तः प्रायः आरम्भिकस्तरे तु वयं वदामः इकारस्य स्थाने यकारः उकारस्य स्थाने वकारः इति तर्हि किमर्थम् इकारस्य स्थाने यकारः तस्यापि विवचनम् अस्माभिः कृतमस्ति अत्र चत्वारः वर्णाः स्थानि स्थानिनः चत्वारः आदेशः चत्वारः इति सन्ति वा अत्र स्थानिनः के के सन्ति इक् प्रत्याहारे के वर्णाः रूल् रुक् ईवु रूलु लु क्षम्यतां रूल् रु तथैव रु इत्येव खलु स्थानिनः दृश्यते वा आदेशाः के सन्ति यवर ल ल ल युवन् रुल् क्षम्यताम् अत्र क्रमः भिन्नः एषः क्रमः युवन् रुल् यवर ल अत्र कति स्थानिनः सन्ति चत्वारि चत्वारः स्थानिनः सन्ति वा चत्वारः स्थानिनः सन्ति स्थानी इति पुल्लिङ्गपदं चत्वारः स्थानिनः इति वक्तुं शक्नुमः वा चिन्तयन्तु पुनरेकवारम् अत्र इति प्रतिनिधिरूपेण अस्ति खलु यद्यपि अत्र इकार इत्येव उक्तमस्ति तेन कति वर्णाः सूचिताः अष्टादश अष्टादशभेदाः इकारस्य एव अष्टादशभेदाः के ते भेदाः ह्रस्वदीर्घप्लुतः अननुनासिक अनुनासिक उदात्त उदात्त अनुदात्त स्वरितः बहु उत्तमं बहु उत्तमम् एते भेदाः अष्टादशभेदाः इकारस्य तथैव उकारस्य ऋकारस्यापि अष्टादश लस्य लकारस्य द्वादश एव ऋकारस्य प्लुतः नास्ति किल ऋकारस्य प्लुतः नास्ति वा लकारस्य नास्ति इति मन्ये ऋकारस्य दीर्घः अपि नास्ति ऋकारस्य दीर्घः अस्ति प्लुतः एव नास्ति एकनिमिषम् एकनिमिषं तत्र अन्येषां किं चिन्तनं ऋकारस्य कति भेदाः ऋकारस्य तु ह्रस्वदीर्घप्लुतः भवति लकारस्य लुकारस्य एव दीर्घः न भवति किन्तु ऋकारस्य तु ह्रस्वाः दीर्घाः प्लुताः भेदाः भवन्ति एव सर्वे भवन्ति अन्तिमः यः वर्णः अत्र लिखितः अस्ति लकारः तस्य हा वदतु युवि महोदय तथैव प्लुताः अपि भवन्ति दीर्घाः केवलं न भवन्ति हा तर्हि आहत्य अष्टादश अष्टादश इकारस्य उकारस्य अष्टादश ऋकारस्य अष्टादश लकारस्य द्वादश आहत्य षट्त्रिंशत् अधिकं त्रिंशत् तर्हि षट्षष्टिः इति मन्ये सत्यं वा षट्षष्टिः खलु तथैव आदेशाः कति सन्ति यकारस्य कति भेदाः द्वयं भेदद्वयमेव अननुनासिक अनुनासिक एकनिमिषम् एकनिमिषम् अत्र षट्षष्टिः वर्णाः अत्र यकारस्य भेदद्वयं यकार ञकार इति तथैव वकारस्य भेदद्वयं लकारस्य एकमेव एव रकारस्य अनुनासिक नास्ति रकारस्य किमपि भेदः नास्ति हा लकारस्यापि अनुनासिक अनुननासिक एते द्वे भेदे आहत्य सप्त सप्त हा तर्हि अत्र प्रश्नः उदेति कस्य स्थाने कः आदेशः इति
तस्मिन् प्रसंगे स्थाने अंतरतमः इति परिभाषा सूत्रम् आगत्य वदति स्थानी स्थानानुगुणमपि निर्णेतुं शक्नुमः नो चेत् बाह्य प्रयत्नान अभ्यंतर प्रयत्नेन नो चेत् अभ्यंतर बाह्य प्रयत्नेन इति अन्य विषय स्पष्टम् एतेषां सर्वेषां वयं पूर्वमेव पठनं कृतवन्तः एतद् पुनरावलोकनमेव अस्मिन् स्तरे अस्तु तर्हि एतस्य विषये कोऽपि प्रश्नः हा तर्हि अन्यत् विषये किमस्ति सूत्रस्य विषये विभक्तिः पदस्य विभक्तिः का इति एकः प्रश्नः तस्य किमपि विवचनं वयं कृतवन्तः अन्यः विषयः अस्ति सूत्रं सूत्रस्य प्रकारः कः इति उदाहरणार्थं सूत्रस्य कति प्रकाराः सन्ति अत्र अन्य कोऽपि वदेत् के सन्ति अन्ये आनन्दमहोदय अपि आगतवान् वा आम् तर्हि आनन्दमहोदय कृपया वदतु सूत्राणां के प्रकाराः अस्माभिः पठिताः पूर्वे पूर्वम् अस्ति वा अत्र महोदय म्यूट् मध्ये अस्ति हा हा कृपया अन्म्यूट् करोतु अत्र तर्हि विद्या महोदय वदतु अन्म्यूट् कृत्वा मीनाक्षी विद्या आं महोदय हा सूत्राणां के प्रकाराः विधिसूत्रम् अस्ति संज्ञासूत्रम् अस्ति अधिकारसूत्रम् लिखामि अत्र विधिसूत्रं क्षम्यताम् अन्यत् किं संज्ञासूत्रं द्वितीयं संज्ञासूत्रं संज्ञासूत्रं क्रमः किमपि भवितुम् अर्हति यथा भवती स्मरति तेन क्रमेणैव वदतु चिन्ता मास्तु अधिकारसूत्रम् अधिकारसूत्रं श्रूयते आनन्द महोदय अत्र मम पुत्रः अस्ति म्यूट् कृतवान् अहं चिन्ता मास्तु चिन्ता मास्तु अस्तु अस्तु वदामि किम् अत्र वदतु महोदय अन्यानि कानि सन्ति इति वदतु भवती कानिचन विधिसूत्रम् अस्तु अस्तु सम्या च विधि सम्या च विधि अधिकारः एकनिमिषं सम्या च परिभाषा च विधिर्नियम एव च अधिकारो अतिदेश अपि अस्ति वा अस्ति अवश्यमस्ति यदि अधिकारो अतिदेशः श्लोकरूपेण भवान् वदति चेत् अवश्यमेव अस्ति परिभाषा च विधिर्नियम एव च अधिकारो अतिदेशश्च षड्विधानि सूत्राणि इति स्मृतवान् उत्तमं भवति भोः कृपया प्रेषयतु सर्वेभ्यः वाट्साप् मध्ये श्लोकः अस्तु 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 महोदय सर्वेषां कृते लाभाय एव उत्तमम् परिभाषासूत्रं नियमसूत्रम् इति भवान् उक्तवान् महोदय उक्तवान् तदनन्तरम् अतिदेशसूत्रम् इति महोदय षष्टिस्थाने स्थाने प्रथम आदेशः तादृशसूत्राणि अपि संज्ञासूत्राणि एव किल तत्र षष्ठ्यन्त्यं पदेन स्थानी सूचितः इति परिभाषासूत्रम् ओ अष्टाध्यायी मध्ये नास्ति अस्ति अस्ति परिभाषासूत्राणि बहूनि अष्टाध्याय्याम् एव सन्ति तानि विहाय अपि अन्यानि परिभाषासूत्राणि सन्ति परिभाषेन्दुशेखरनाम्ना एकः प्रसिद्धग्रन्थः अस्ति तत्र आहत्य षष्ठी वा उपषष्टिः सूत्राणि सन्ति तत्र परन्तु बहूनि परिभाषासूत्राणि तु अष्टाध्याय्याम् एव अन्तर्भूतानि
तर्हि किमर्थं प्रथमोऽध्याये प्रथमसूत्रमेव तादृशसूत्रं न सन्ति षष्ठीस्थाने प्रथम आदेशः इति? प्रथमं तत्तेव आवश्यकं किल, अनन्तरमेव अन्यत् सूत्रम्? आमामाम्, उत्तमः प्रश्नः. महर्षिपाणिनिना, भगवता पाणिनिना कया विवक्षया सूत्राणां क्रमः विवक्षितः इति गभीरविषयः. तस्य विषये इदानीं चिन्ता मास्तु, परन्तु भवत्याः प्रश्नः तु समीचीनः एव. तर्हि प्रायशः किं दृश्यते, यत्र यस्य सूत्रस्य आवश्यकता भासते तत्र एव सूत्रम् उक्तमस्ति. प्रायशः प्रारम्भे संन्यासूत्राणि, परिभाषासूत्राणि, अनन्तरं विधिसूत्राणि इति तादृशं नास्ति तत्र इति तु सत्यमस्ति. तर्हि सूत्राणाम् एते प्रकाराः. विधिसूत्रस्य उदाहरणं किम्? क्षम्यतां, कोऽपि अन्येन वक्तव्यं. जयकृष्णमहोदय वदतु, सर्वेषां सूत्रप्रकाराणाम् एकैकम् उदाहरणं ददातु कृपया. विधि इको यण अचि. उत्तमम्. इकः यण इको यण अचि, अस्तु. हा, तर्हि न लिखामि, भवान् वदतु एव अग्रे सरेम. संज्ञासूत्रम् आदिङ्गुणः. हा, संज्ञासूत्रं भवान् उक्तवान्, अत्र लिखामि, यद्यपि वयं यथा वयं न दृष्टवन्तः. आदिङ्गुणः किमपि प्रतिपादनं करोतु भवान्, किमर्थम् एतत् सूत्रं संन्यासूत्रम् इति? गुणः इति, गुणः के के वर्णाः इति संन्यासूत्रस्य संन्यासूत्रेण तस्य डेफिनिशन् अस्ति, के के वर्णाः सन्ति. उत्तमम्, उत्तमं. तर्हि अत्र किं भवति, एतस्मिन् सूत्रे गुणः इत्यस्य संज्ञा भवति. गुणः इत्युक्ते किं? गुणः इत्यनेन के के वर्णाः सूचिताः इत्यस्य संज्ञा भवति अत्र. तर्हि महोदय वदतु. सत्यं सत्यं, बहु उत्तमं, बहु उत्तमम्. अत्र अदेङ्गुणः. हा, तर्हि के के वर्णाः तत्र अन्तर्भूताः? अत्, आत्, एन् न तु आत्, यथा युबि महोदयेन उक्तमस्ति. एङ् क्षम्यताम्, अत् एङ् खलु, अत् एङ्, तत्र सन्धि भवति. कः सन्धि अत्र? जस्त्वसन्धि. न न, जस्त्वसन्धि. तत्र युबि महोदय वदतु. सा तु उक्तवती, परन्तु तस्य एव निरूपणं करोतु, कथम् अत्र जस्तु सन्धिः इति. जलां जषन्ते. उत्तमं. तत्र तु जलां प्रत्याहारे तकार अन्तर्भूतः. जल् प्रत्याहारे, जल् प्रत्याहारे तद् पदान्ते, अच् पदान्ते एङ् अस्ति. एङ् प्रत्याहारे ए ओ न, तस्य न, अत्र तु तकारस्य दकारः किमर्थं भवति इत्येव प्रश्नः खलु. सो तत्र तस्य तवर्गस्य तृतीय वर्ण दकारः अस्ति. कस्मिन् प्रत्याहारे? तेन कारणेन तृतीयवर्णः कस्मिन् प्रत्याहारे भवति? तस्य प्रत्याहारस्य किं नाम? जल् प्रत्याहारे तु तकारः अस्ति खलु, तस्य स्थाने यस्य आदेशः प्रत्याहारे. उत्तमं, तस्य स्थाने जश् आदेशः, जश् प्रत्याहारे दकारः. उत्तमं, जलां स्थाने
जस आदेशः पदान्ते झलाम जशोन्ते अत्र अत इति पदम पदसंज्ञा अस्ति तस्मात् कारणात् तकारस्य स्थाने दकारः मिलित्वा अदेङ् गुणः तर्हि अत्र किं भवति संज्ञासूत्रम् एतेन सूत्रेण गुणः इत्यस्य संज्ञा अत्र गुणः इत्यनेन किं ज्ञातम् अस्माभिः गुणस्य नामकरणं भवति तदेव भवति न तु सत्त्वरजस्तमगुणाः इति वयं पूर्वमेव पठितवन्तः अत्र व्याकरणशास्त्रे गुणः इत्यस्य अन्यत् अन्यः किमपि अर्थः नास्ति गुणः इत्यनेन अकारः एकारः ओकारः एते एव वर्णाः सूचिताः तदेव हा तर्हि गुरुमहोदय अधिकारसूत्रम् इत्यस्य उदाहरणं वदतु किमपि अधिकारसूत्रम् इत्युक्ते किं तस्य किमपि उदाहरणं उक्त्वा प्रतिपादनं करोतु नमो ह्रस्वादि ह्रस्वादचि नमो नित्यम् तत् किं तत्र अधिकारसूत्रं किम् तत्र ङम् तस्य विवरणम् अत्र दत्तमस्ति एकनिमिषं महोदय अत्र वयं किं कुर्वन्तः अत्र सूत्राणां के प्रकाराः तस्य विषयस्य पुनरावलोकनम् अत्र षड् प्रकाराः इति लिखितः खलु विधिसूत्रं संज्ञासूत्रं तर्हि विधिसूत्रम् इत्यस्य उदाहरणं केनचित् उक्तमस्ति इको यणयचि इति विधिसूत्रेण किं भवति कापि विधिः सूचिता भवति विधिः इत्युक्ते कार्यं तत्र तर्हि इकः स्थाने यण आदेशः इति कार्यं विहितं सूत्रेण विहितं तस्मात् कारणात् इको यणचि इति विधिसूत्रं न तु संज्ञासूत्रं नदिकाधिकारसूत्रं किन्तु इको यणचि इति विधिसूत्रं किमर्थम् एतेन सूत्रेण कार्यं विहितम् अस्ति तस्मात् कारणात् एतत् सूत्रं विधिसूत्रम् तथैव संज्ञासूत्रम् इत्यस्य विषये युबि महोदयेन इदानीमेव उक्तमस्ति एतद् उदाहरणम् अदेङ्गुण जयकृष्णमहोदयेन उक्तमस्ति तथा भवान् अधिकारसूत्रम् इत्युक्ते किं तस्य किमपि उदाहरणं स्मरति चेत् वदतु उदाहरण नमो ह्रस्वादचि नमो नित्यम् एतत् स्तोत्रम् अधिकारसूत्रं सूत्रमस्ति किमर्थं तत् सूत्रम् अधिकारसूत्रम् तत्र प्रसक्तिः अधिकारसूत्रम् इत्युक्ते किं कोऽपि अन्यः साहाय्यं करोति वा स्मिता महोदय अस्ति वा अत्र संहितायाम् उत्तमं तर्हि किं तस्य विषये वदतु अग्रे यदि विधिसूत्रं आद्गुणः इति अस्ति चेत् आत् अचि पूर्वपरयोः एकः गुणः संहितायाम् इति आगच्छति संहितायां पूर्वतन सूत्रे अस्ति तत् अधिकारसूत्ररूपेण अग्रे अपि आगच्छति बहु उत्तमं तर्हि अवगतं वा गुरुमहोदय तर्हि अत्र आद्गुणः इत्येव सूत्रमस्ति अष्टाध्याय्यां यदि सूत्राणि पठामः चेत् आद्गुणः इत्येव सूत्रं दृश्यते परन्तु तत्र एतस्य सूत्रस्य कार्यं यदा कुर्मः तस्मिन् अवसरे सर्वं स्पष्टं न भवति एतेन सूत्रेण एव तत्र अन्येषां सूत्राणामपि साहाय्यम् आवश्यकं तत्र साहाय्यमपि द्विविधा भवितुम् अर्हति तस्य विषये कोऽपि वदतु तस्य विषये स्मिता महोदय एव वदतु किं महोदय अहम् उक्तवान् कस्यापि सूत्रस्य कार्यं यदि वयं द्रक्ष्यामः चेत्
तत्र सूत्रे कानिचन पदानि सन्ति तैः पदैः अस्माभिः किमपि ज्ञानं भवति परन्तु प्रायशः तस्य सूत्रस्य पूर्णमर्थं ज्ञानार्थम् अन्येषां पदानामपि आवश्यकता भवति तानि अन्यानि पदानि कस्मात् आगच्छति इति प्रश्नः अनुवृत्तिः इति अस्ति वदतु किं भवति इत्युक्ते सूत्रं लघुत्वं कारणेन एकं वा द्वे वा पदानि भवन्ति अतः पूर्णतया अवगमनार्थं पूर्वस्मिन् सूत्रेण पदानि योजयित्वा पठनम् आवश्यकम् बहु उत्तमं तर्हि पदानि अनुवृत्तिरूपेण आगच्छन्ति नो चेत् अधिकारसूत्रेण अपि आगच्छन्ति इत्येव विषयः स्पष्टं तर्हि अत्र अधिकारसूत्रं किं करोति यदि एकस्य एव पदस्य बहुषु सूत्रेषु अनुवृत्तिः भवति तर्हि एकमेव सूत्रम् आगत्य वदति मया अन्यत् किमपि कार्यं नास्ति एतस्य सूत्रस्य अनन्तरं बहुषु सूत्रेषु एतस्मिन् सूत्रे यानि पदानि सन्ति तेषां प्रभावः दृश्यते इत्येव तद् अधिकारसूत्रम् अनुवृत्तिः यदा भवति प्रायः यत् पदम् अनुवृत्तम् अस्ति तत् पदं विहाय अन्यानि अपि पदानि सन्ति पूर्वस्मिन् सूत्रे यथा उदाहरणार्थम् इको यण् अचि अत्र अचि इति यत् पदमस्ति तदेव पदम् अन्यस्मिन् सूत्रे अपि एचोयवायावः तत्रापि अनुवृत्तम् अचि इत्येव तर्हि संहितायाम् इति एकमेव सूत्रमस्ति अन्यत् किमपि कार्यं न करोति तस्य कार्यम् एकमेव अस्ति तस्मात् सूत्रात् अनन्तरं बहुषु सूत्रेषु तस्य एव अनुवृत्तिः तस्मात् कारणात् अधिकारसूत्रमिति भिन्नः प्रकारः सूत्रस्य स्पष्टम् परिभाषासूत्रं विद्यामहोदय वदतु अन्म्यूट् कृत्वा कृपया म्यूट् मध्ये अस्ति इदानीमपि विद्यामहोदय आम् महोदय परिभाषासूत्रं उदाहरणम् अस्ति आदेः परस्य बहु उत्तमम् उदाहरणं भवती उक्तवती आदेः परस्य तेन किम् स्मरति वा भवती पूर्वसवर्णसन्धि मध्ये पठितवन्तः आदेः परस्य इत्युक्ते न स्मरामि महोदय विवरणं तु अहं न स्मरामि अस्तु अस्तु तर्हि आदेः परस्य अत्र किं भवति यदि परपदं यत् अस्ति तत्र कुत्रचित् कार्यं भवति इति सूत्रेण विहितः चेत् प्रश्नः उदेति तत्र कार्यं कुत्र भवेत् इति तस्मिन् प्रसङ्गे एतत् सूत्रमागत्य सन्देहस्य निवारणं करोति परस्य पदस्य आदिमयः वर्णः तस्य स्थाने इत्येव उदाहरणं स्मरति वा परसवर्णसन्धेः तदपि अन्यत् परिभाषासूत्रम् आद्यन्तौ टकितौ उत्तमं तत् सूत्रं किं वदति युबि महोदय वदतु यदि संज्ञा अस्ति तत्र तु आदि तस्य प्रयोग सवर्ण तस्य आद्यन्तोटकितो इति परिभाषासूत्रम् आगमस्य विषये खलु यदि आदेशः अस्ति चेत् तत्र सन्देहः न भवति
कथम तत्र तु सूत्र मध्ये तस्य विवरणं कस्य स्थाने इति उक्तमस्ति आगमः कुत्र भवति तस्य टकितौ आदिन्तौ टकितौ सहायं वयं ज्ञातुं शक्नुमः सत्यम् आदेशः अस्ति चेत् आदेशः कथम् अस्ति शत्रुवत् इत्युक्ते कस्यापि स्थाने आदेशः आगत्य यस्य स्थाने आगच्छति तं बहिर्निर्गच्छति स्पष्टं यथा प्रति एकः अत्र इकारस्य स्थाने यकारः आगत्य तिष्ठति इकारं बहिः निर्गच्छति प्रेषयति इकारः निर्गच्छति स्पष्टं परन्तु यत्र एक्साक्ट्लि शत्रुवत् आगमः किं करोति यः स्थाने अस्ति तस्य समीपे एव आगत्य तिष्ठति मित्रवत् तर्हि समीपे आगत्य तिष्ठति चेत् तत्र विकल्पः भवति तस्य पूर्वं भवेत् वा परं भवेत् प्राक् भवेत् वा पश्चात् भवेत् इति प्रश्नः वदति स्पष्टं वा आगमः मित्रवत् आगत्य स्थानिनः समीपे तिष्ठति इति स्पष्टं तस्य विषये कोऽपि क्लेशः नास्ति खलु तर्हि तत्र तस्मिन् प्रसङ्गे प्रश्नः उदेति आगमः स्थानिनः प्राक् भवेत् वा परं भवेत् इति सन्देहः उदेति तस्य सन्देहस्य निवारणार्थम् अद्यन्तौ टकितौ इति परिभाषासूत्रं वदति यदि आगमः टित् अस्ति चेत् आदिः कित् अस्ति चेत् अनन्तरं तस्य आविर्भावः भवति इति स्पष्टं तदपि उत्तमम् उदाहरणं तर्हि नियमसूत्रस्य अधिदेशस्य सूत्रस्य विषये वयं दीर्घतया चर्चां न कृतवन्तः तस्मात् कारणात् तस्य इदानीं चर्चा मास्तु अनन्तरं यदा तादृशानि सूत्राणि आगच्छन्ति तदानीं द्रक्ष्यामः तर्हि अग्रे सरेम तर्हि एतस्य विषये रामेश महोदयस्य कोऽपि प्रश्नः अस्ति वा प्रायः एतत् सर्वम् अवलोकनं सर्वेषां कृते तथैव नूतनस्य आगतस्य जनस्य कृते अपि अस्ति अस्ति वा प्रश्नः कोऽपि महोदय केऽपि अस्तु अस्तु तर्हि अस्तु महोदय एकः प्रश्नः अस्ति ओ लक्ष्मी महोदय भवती अपि अस्ति वा भवती अत्र न दृष्टवान् अहं अस्तु अस्तु क्षम्यतां हा वदतु भगवत् शक्तिः इति द्वे शब्दाः स्तः द्वौ शब्दाः स्तः अत्र यदि ऐ मीन् सन्धिकार्यं करणीयम् अत्र द्वौ मार्गौ स्तः एकः एव एकः स्तोश्चुनाश्चुः इत्यत्र सूत्रस्य प्रसक्तिः अस्ति एकनिमिषं महोदय एतस्य अध्ययनं न कृतवन्तः खलु छत्वसन्धिविषये छत्वसन्धिपुस्तके अस्ति आम् अस्ति अस्ति परन्तु अस्माकं कक्षायां वयं दृष्टवन्तः वा न प्रायः न दृष्टवन्तः वा तदेव मम स्तोश्चुनाश्चुः अपि कार्यं करोति किन्तु अन्ततो गत्वा अन्यत् एकं सूत्रम् आगत्य कार्यं करोति अन्यत् अपि अस्ति तथैव मम तथैव मम प्रश्नः अपि अस्ति एकः मार्गः तु स्तोश्चुनाश्चुः इत्यत्र सूत्रस्य प्रसक्तिः अस्ति अन्यः मार्गः तु जलां जशन्ते अनन्तरं स्तोश्चुनाश्चुः अनन्तरं खरिच अनन्तरं षश्चोटि इत्यत्र सूत्रस्य प्रसक्तिः अपि आगच्छति अतः अहं चिन्तयामि कस्मिन् मार्गे गन्तव्यम् इति यत्र विकल्पमस्ति तत्र भवत्याः विवक्षानुगुणं भवितुं गन्तुं शक्नोति भवती तर्हि किं कुर्मः एतस्य एकवारं भवती पृष्टवती इत्यस्मात् कारणात् एकवारं वदामि तर्हि अनन्तरं छत्वसन्धिविषये यदा पठनं भवति तत्र
पुनः स्पष्टता भवेत् भविष्यति. तर्हि अत्र किं भवति, आरम्भे किं भवति, भगवत् इति पदं खलु. तर्हि कस्य सूत्रस्य प्रसक्तिः अत्र? न आरम्भे सर्वदा जलां जुषन्ते इति कार्यं. तथैव मम प्रश्नः महोदय, द्वात्रिंशत् पुस्तके सोरि पुटे भगवत् शक्तिः उदाहरणम् अस्ति. तत्र इत्यत्र सूत्रस्य प्रसक्तिः अस्ति स्तोश्चुनाश्चुः कृत्वा भगवत् शक्तिः. अत्र पश्यतु एकवारं, वयं प्रक्रिया द्रक्ष्यामः, अनन्तरं पुस्तके किम् अस्ति तत् द्रक्ष्यामः. भगवत् शक्ति इति प्रथमं स्पष्टं सर्वैः. इदानीं किं भवति, जलां जश्वन्ते इत्यनेन सूत्रेण तकारस्य स्थाने दकारादेशः इति स्पष्टम्. इत्यस्मिन् प्रसङ्गे किं भवितुम् अर्हति, अन्ये केऽपि भवति वा, कथं प्रतिपादयतु एकवारं? दकारः तवर्गे अस्ति, अतः तवर्गस्य स्थाने चवर्गः. पूर्णं वक्तव्यम्. अत्र निमित्तानि कानि सन्ति? अत्र अस्ति दकारः, सः तु गणस्य सदस्यः. अत्र किमस्ति, शकारः परः वर्णः. उत्तमम्. अतः स्तोः चुना श्चुः क्षम्यतां, श्चुः इति सूत्रम् आगत्य कार्यं करोति. अत्र शैलजा पिम्मारोजु महोदय, अत्र वदतु किं कार्यं भवति. भवती किमपि न उक्तवती एतावत् पर्यन्तं, तस्मात् कारणात् पृच्छन् अस्मि. स्थाने आरम्भे एतत् सूत्रं किं वदति इत्यस्य एव प्रतिपादनं करोतु, अनन्तरं कार्यं किम् इति. स्तोः चुनाश्चुः इत्यनेन सूत्रेण किं कार्यं विहितम्? अस्तु, तर्हि किं भवति एतेन सूत्रेण, कस्य प्रभावेण, कस्य परिवर्तनम् इत्यत् किमपि वदतु. स्तोः स्थाने शकारः आदेशः भवति. हा, श्चुना इत्युक्ते श्चुना प्रभावेन श्चुः आदेशः इति सूत्रस्य अवगमनं कथं भवति? स्तोः स्थाने श्चुना प्रभावेन चुः आदेशः भवति. उत्तमं. तर्हि अत्र दकारः अस्ति तु गणे, तर्हि स्तोः इत्यत्र अन्तर्भूतः. अत्र शकारः अस्ति, तर्हि श्चुना प्रभावेन इति वक्तुं शक्नुमः. तर्हि श्चुः इत्यस्य आदेशः इत्युक्ते सकारस्य स्थाने शकारः, तकारस्य स्थाने चकारः, एतादृशं परिवर्तनं भवितुम् अर्हति. तर्हि किं भवति कार्यम् अत्र? उदाहरणं वक्तुम्, अत्र एतस्मिन् उदाहरणे अत्र तु दकारः अस्ति, स्तु मध्ये अस्ति, तर्हि दकारस्य स्थाने कस्य आदेशः इति प्रश्नः. अत्र पश्यतु एकवारं, स्तु मध्ये के वर्णाः? सकारः, एतादृशं खलु. अनन्तरं इति स्चु मध्ये के के सन्ति, सकारस्य स्थाने कस्य आदेशः? ष. तर्हि
J anantaram J and Ya Iti iti varna Pastam Tari sakarasya sthane shakaraha Dantya sakarasya sthane talavya shakaraha Dantya takarasya sthane talavya chakaraha Ete adeshaha Ete na sutrena suchitaha Pastam Tari ityasmin udaharane Dakarasya sthane kasya adeshaha जकार स्पष्टम हाँ तर्य त्रिकिम भवति भगव भगवत शक्ति भगवत हाँ ज भवति एतेन सूत्रेण एतत् स्पष्टम हाँ तर्य अग्रे सरेम इत्यस्मात् अनन्तरं किं भवति शक्ति करिच का वदति लक्ष्मी महोदय वा आम महोदय हां वदतु तर्हि अत्र खरीच इति सूत्रं खरीच इति न भवति किल महोदय शकारः खरि वर्णः नाम आम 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 खरीच खर प्रत्याहारे के वर्णः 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 नास्ति अस्तु तर्हि शैलजा महोदय वदतु खर प्रत्याहारे के वर्णः प्रथम द्वितीय सदस्याः वर्गीय व्यञ्जनानि अनन्तरं श श स उत्तमं तर्हि श श स अनन्तरं अग्रे हा श श स इत्येव तर्हि आहत्य कति वर्णाः त्रयोदश बहु उत्तमं त्रयोदश वर्णाः खर् प्रत्याहारे तेषु अन्यतमः तालव्य शकारः हा तर्हि खरीच किं वदति खरीच इति सूत्रं करिच परे करिवर्णः अस्ति चेत् पूर्वस्य पदस्य अन्तिमवर्णः स्थाने प्रथमवर्णः वर्गीय प्रथमवर्णः आदेशः भवति चर् आदेशः चर् आदेशः चर् इत्यस्य आदेशः उत्तमं तर्हि कः प्रश्नः अस्ति वा इत्यस्य विषये तर्हि जकारस्य चर् आदेशः किं भगवत् शक्तिः चकारः जकारः कस्य गणे अस्ति च वर्गे कस्य कस्मिन् वर्गे च वर्गे च च ज च वर्गस्य प्रथमवर्णः चकारः च एव हा तर्हि अत्र किं भवति भगवत् क्षम्यतां शक्तिः स्पष्टम् एतावत् पर्यन्तम् हा तर्हि अत्र किं भवति अत्र एतानि सूत्राणि अस्माभिः पूर्वमेव पठितानि खलु जलां जशन्ते स्तोः शुनाशुः खरीच इत्यत्र किमपि नूतनः विषयः अस्ति वा नास्ति हा तर्हि अत्र किं भवति अन्यत् सूत्रमस्ति तत्र सूत्रस्य छयः परे शकारस्य स्थाने छकार आगच्छति शश्छोटि इति एतं सूत्रं सूत्रमस्ति शश्छोटि इति तर्हि पदच्छेदं करोतु एतस्य सूत्रस्य युवि महोदय अन्य कोऽपि एतावत् पर्यन्तं न उक्तवान् वा सर्वे उक्तवन्तः इति मन्ये सुनीता भगिनी अस्तु तर्हि शैलजा महोदयेन उक्तमस्ति सुनीता महोदया वक्तव्या इति तर्हि सुनीता महोदय वदतु पदच्छेदं करोतु कृपया अत्र अस्ति एतेन साहाय्यं भवेत् छ फॉर थ था था बिकम्स छ तरी पद छेदम आरंभे किम अस्ति शस् छोटी यत्र कुत्रापि प्रायः शकारः मध्ये आगच्छति तर्हि यथा उदाहरणार्थं
becomes sha. That is Ramascha. Ramascha iti vadami chit kim asti tatra. Ramascha. Ramascha iti likhami chet. Tasya kim bhavati? Rama. Pratak rupena. Rama. Ramaha. Ramascha. यद्यपि सूत्रानुगुणं विसर्गसन्धि विषयम् अस्माभिः न पठितं किन्तु पूर्वमेव पूर्वस्मिन् वर्षे कदा इति न स्मरामि अस्माभिः विसर्गसन्धि विषये तु पठितः तर्हि रामश्च इत्युक्ते रामः च एतद् वयं जानीमः हा तर्हि अत्र किं भवति षष्ठोटि अस्ति चेत् शः अनन्तरं छोटि इति अत्रापि यदि मध्ये एतादृश अवग्रहचिह्नः अस्ति चेत् किं सूचयति पूर्व तर्हि किं भवति तेन अटि अन्ते अस्ति तस्मात् पूर्वं किं मध्ये किम् अस्ति जयकृष्ण महोदय उक्तवान् वा शः छः अटि इत्येव सूत्रं शश्चोटि शः छः अटि तस्य किमर्थम् अत्र वयम् एतत् सूत्रम् इदानीमेव दृष्टवन्तः तर्हि अनुवृत्तिसूत्रसहित सूत्रमत्र लिखामि तर्हि राइट सर छः अटि देन द ओकार इज कमिंग फॉरवर्ड बिकॉज इन दैट छः अटि व्हेन द विसर्ग संधि गोज अप वी नो द शः कम्स दैट अनुस्वर कम्स बिकॉज ऑफ अ बट द छः बिकम्स छो राइट अवग्रह कम्स बिकॉज ऑफ अ या अवग्रह कम्स बिकॉज ऑफ अ बट द छः बिकम्स छो ओकार कथं भवति विसर्गसन्धि एव विसर्गसन्धेः अन्यत् अपि परिवर्तनम् अस्ति विसर्गस्य स्थाने उकारादेशः अत्र अन्तिमस्य अकारस्य उकारादेशस्य मेलनेन अ उ मेलनेन तत्र वृद्धिः भवति गुण भवति गुण भूत्वा छो भवति नो बट् देयर इज नो छु राइट इट हैज टू बी दैट फॉर दैट ओ इट बिकम उ प्लस अ बिकम्स ओ अत्र उदाहरणं लिखामि अहं रामः गच्छति एतस्यैव सन्धिं भूत्वा किं भवति रामो गच्छति स्पष्टं कथम् अत्र किम् अभवत् विसर्गस्य स्थाने उकारः एतस्यापि पठनं कुर्मः हल् सन्धिः समाप्तेः अनन्तरं तर्हि अत्र प्रक्रिया का भवति राम तदनन्तरं विसर्गः विसर्ग एकमेव लेखितुं न शक्नोमि अत्र तर्हि विसर्गस्य स्थाने उकारः आगच्छति इति चिन्तयतु स्पष्टम् अत्र किं भवति राम ओ इत्यत्र अकार उकारयोः मेलनेन का सन्धिः ओकारः कः सन्धिः सः सत्यं सूत्रं किम् गुणसन्धि विधायक सूत्रं किम् न न न तत्तु संज्ञासूत्रं आद् गुणः इति सूत्रं सूचयति आद् गुणः भवति अत्र अकारः अस्ति अन्तिमः वर्णः तस्य स्थाने गुणादेशः अकार उकारयोः पूर्वपरयोः स्थाने स्पष्टम् अचि परे आद्गुणः अचि परे अत्रापि इको यणचि इत्यत्र अनुवृत्तम् अस्ति अचि इति पूर्वपरयोः एकादेश इत्यपि अनुवृत्तम् अस्ति सर्वे स्मरन्ति खलु पुनरावलोकनं कुर्मः तस्यापि किन्तु अत्र अकार ओकारमेलनेन रामो इति भवति गच्छति स्पष्टं तर्हि अत्र अस्माकम् उदाहरणे किं भवति छकारस्य स्थाने छो भवति ओकारः अन्ते तदनन्तरम् अकारः एतस्मिन् प्रसङ्गे एतस्य अकारस्य लोपः इति चिन्तयतु पूर्वरूपसन्धिः भूत्वा छोटि इति भवति स्पष्टं हा तर्हि एतस्य सूत्रस्य सर्वे लिखन्तु
एतस्यैव अध्ययनं कुर्मः एतस्यां कक्षायां. कः समयः? हा, समयः अस्ति खलु. हा, तर्हि अनुवृत्तिसहितसूत्रमस्ति. एतस्य सूत्रस्य संख्या आरम्भे लिखतु. अष्टमोऽध्यायस्य चतुर्थपादस्य द्विषष्ठितमसूत्रम् इति यत्र डाट् डाट् इति लिखतु. मया डाट् लिखितव्यं चेत् मोड् परिवर्तनं करणीयं. महोदय, सन्धिपुस्तके तु इति अस्ति. सत्यं सत्यं सत्यं. किमर्थं भवान् एकं पूर्व? मम दोषः तदेव, किमपि अन्यत् नास्ति. पूर्वमपि तथैव आसीत्. कुत्र? प्रायः तत्र तस्य आप् मध्ये सर्वदा एकं न्यूनं करोति. स्तोष्टु नाष्टुः तत्र वा अभवत् वा? ओहो, आम् आम्, आफ्सेट् अस्ति वा कुत्रापि? द्रक्ष्यामः. तर्हि अत्र 63 अस्ति वा यत्र भवन्तः पश्यन्तः? सन्धिपुस्तके 63 अस्ति. तर्हि 63 एव अस्ति. मम पुरतः अन्यत् एकं करपत्रम् अस्ति, तत्रापि 63 एव अस्ति. तर्हि अस्माकम् अत्र प्रामुख्येन किम् अवगन्तव्यं, कत्र कुत्र अवधानं भवेत् इत्युक्ते अष्टादयस्य चतुर्थपादे तत्र विशेषकार्यं भवति खलु. किमस्ति विशेषकार्यं? त्रिपादी भवति. त्रिपाद्यां भवति. त्रिपाद्यां भवति इत्यनेन किं भवति? कस्य सूत्रस्य प्रसक्तिः? पूर्वत्रासिद्धम्. उत्तमं. तर्हि त्रिपाद्यां यानि सूत्राणि सन्ति तत्र अन्यत् किमपि सूत्रमस्ति चेत् तत् सूत्रं पूर्वं सूत्रं प्रति असिद्धम् अस्ति इति विषयः. तर्हि सः भिन्नविषयः. तर्हि अत्र अस्माकं अस्माभिः किम् अवगन्तव्यम्? एतस्य सूत्रस्य संख्या अष्टाध्यायस्य चतुर्थपादे त्रिषष्टितमसूत्रम् इति षष्ठोटि. अनुवृत्तिसहितसूत्रमस्ति पदान्तात् झयः शः छः अटि संहितायां अन्यत्तरस्याम् सूत्रे कानि पदानि सन्ति? एतानि एव, शः छः अटि, एतानि एव. परन्तु संहितायाम् इत्यस्य अधिकारसूत्रम् अधिकारः, अन्यत्तरस्याम् इत्यस्य अनुवृत्तिः, पदान्ते इत्यस्य अधिकारः तस्य अत्र पदान्तात् इति विभक्ति अनुगुणं परिवर्तनं विभक्तिपरिणामेन पदान्तात् भवति. तर्हि आहत्य सूत्रस्य अनुवृत्तिसहित एतद् लेखनं पदान्तात् झयः शः छः अटि संहितायाम् अन्यत्तरस्यां. लिखितं वा सर्वैः? तर्हि एतस्य अर्थः कः इति द्रक्ष्यामः अत्र. तर्हि पदान्तात् का विभक्तिः? पञ्चमी. किं सूचयति? पूर्वनिमित्तं परकार्यं. परकार्यं सूचयति. पदान्तात् इति इत्यत्र विशेषणरूपेण आगच्छति. कस्य विशेषणं? झयः, झयप्रत्याहारस्य विशेषणं पदान्तात् झयः. तस्य परं शः अस्ति चेत् अत्रापि पञ्चमी. तस्य परम् अट् अस्ति चेत् पदान्तात् झयः परे शकारस्य स्थाने अत्र षष्ठीविभक्ति, क्षम्यताम्, विभक्तिरूपम् एकवारं द्रक्ष्यामः. अत्र पदान्तात् इत्यस्य पञ्चमी, स्पष्टं? झयः पञ्चमी, शः षष्ठिः, छः प्रथमान्तम्, अटि तु सप्तम्यन्तम् इति तु वयं जानीमः. शः षष्ठ्यन्तं, छः प्रथमान्तं, झयः पञ्चम्यन्तम्,
शह प्रथमांत रूपम कथम भवेत शह वा शह षष्टी षष्टी इति उक्तवान तर्हि प्रथम रूपम किम शह इति षष्ट्यंतम किंतु छह इति प्रथमांत मात्र आ महोदय अहम शह इत्यस्य प्रथम रूपम किम इति वा यदि शह इत्येव षष्ठ्यन्तम् अस्ति चेत् तस्य प्रथमान्तं रूपं किम् इति प्रश्नः उत्तमप्रश्नः किं भवति भवती एव वदतु उदाहरणं वदामि भवतः भवतः नाम किं भवत्याः नामस्य प्रथमः वर्णः एव अस्ति तथैव तर्हि श इत्येव अस्ति चेत् तस्य किं भवति एतस्य एकवचनरूपाणि वदतु एकवारम् श इति प्रथमा विभक्ति एकवचनं द्वितीय विभक्ति शम शम श्ना शा शा शे शह शह शि उत्तमं भवती एव जानाति सर्वं तर्हि अत्र शह शह इति पञ्चम्यन्तं षष्ठ्यन्तम् अस्ति चेत् तस्य प्रथमा विभक्तिरूपं श इत्येव शकारः तर्हि कुत्रचित् महर्षिपाणिनिना श इत्येव चिन्तितं कुत्रचित् अत्र छ इत्यनेन छकार एव सूचितः अस्ति अत्र छ इति प्रथमाविभक्त्यन्तं प्रथमान्तं स्पष्टं वा एतस्य विषये व्याख्यानस्य साहाय्यम् आवश्यकं कुत्रचित् तर्हि अधुना तु सूत्रस्य अर्थः कः इत्यस्य विषये एव अस्माकं चिन्तनं तर्हि किं वदति एतत् सूत्रम् अत्र विभक्तिविषये तु वयं दृष्टम् अटि अटि इत्युक्ते का विभक्तिः तत्तु स्पष्टमेव सप्तमी अट् प्रत्याहारे अट् प्रत्याहारे के के वर्णाः क्षम्यतां कोऽपि अन्यः वदेत् अत्र पुनरेकवारं शैलजा महाराजु पे महाराजु वदतु कृपया अट् प्रत्याहारे के वर्णः अस्ति वा महोदय आमाम् अन्म्यूट् कृतवती वदतु कृपया अट् प्रत्याहारे के वर्णाः अन्तर्भूताः न श्रूयते महोदय कृपया उच्चैः वदतु अत्र नकारस्य तु लोपः खलु अयु ऐ औच् तर्हि चकारपर्यन्तम् एव गतवती भवती तस्मात् अनन्तरं अग्रे अपि हयवर तावदेव वा स्थगयामः अत्र किमर्थम् अटि अटि उत्तमं हयवरट् तस्मात् तर्हि अत्र के वर्णाः अन्तर्भूताः सर्वे स्वराः अन्तस्थाः बहु उत्तमं तर्हि हयवर इत्यनेन तर्हि कः अर्थः अटिपरे छः आदेशः कस्य स्थाने शकारस्य स्थाने सः शकारः कुत्र भवति पदान्तात् झयः परे इत्युक्ते अत्र पश्यतु कीदृशी स्थितिः अस्ति अत्र अत्र पदान्ते कः वर्णः चकारः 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 झय प्रत्याहारे अन्तर्भूतः अस्ति वा जयप्रत्याहारे जयप्रत्याहारे के वर्णाः जयकृष्णमहोदय वदतु नो चेत् विद्यामहोदय वदतु बहुकालात् किमपि न उक्तवती सा जयप्रत्याहारे के वर्णाः अन्
अनुनासिक अनुनासिक वर्णाः बहु उत्तमं बहु उत्तमं तर्हि अननुनासिक वर्गीय व्यञ्जनानि आरम्भे वर्गीय व्यञ्जनानि वक्तव्यम् अस्ति खलु अस्तु तेनैव वर्गीय व्यञ्जनानि उत्तमम् उत्तमं तर्हि तत्र अत्र उदाहरणे पदस्य अन्ते चकारः तस्य गणना भवति वा न भवति चकारः चकारः गणना भवति झय प्रत्याहारे अस्ति अस्ति उत्तमं पदान्ते अस्ति वा सः चकारः पदान्ते आम् पदान्ते अस्ति उत्तमं तर्हि पदान्तात् झयः पदान्तात् झयः तस्य परं शकारः अस्ति अत्र हा तर्हि तस्य स्थाने किं भवति छकारस्य आदेशः हा कदा यदि तस्मात् पूर्वम् एतस्य शकारस्य अनन्तरम् अट् प्रत्याहारस्य कश्चित् वर्णः भवति चेत् अत्र शकारस्य परं किम् अस्ति शकारस्य परं चकार जयवर् जय कः वर्णः इति वदतु आरम्भे चकारः गुरु गुरु महोदय प्रश्नः अस्ति अत्र शकारस्य परं कः वर्णः एतस्मिन् ककार अस्ति वा युबि महोदय इकार अस्ति वा सुनीता महोदय अकारः भोः भवन्तः भवन्तः चिन्ता चिन्तयति ककारः तर्हि स्मिता महोदय स्मिता महोदय वदतु शकारस्य परम् अकारः बहु उत्तमम् कथं तर्हि अत्र शक्तिः अनुपुरि वदतु एतस्य अकारः तर्हि अत्र अनुपूर्वी किं भवति शकारः अकारः ककारः तकारः इकारः विसर्गः विसर्गः अहं न लेखितुं शक्नोमि अत्र तस्मात् कारणात् नास्ति अस्ति इति चिन्तयतु स्पष्टं तर्हि शकारस्य अनन्तरं किम् अस्ति अत्र यद्यपि लेखने अत्र इकारः दृश्यते तदनन्तरं ककारः दृश्यते परन्तु सर्वैः तस्मात् पूर्वमेव स्थितस्य अकारस्य विस्मरणम् अभवत् कस्यचित् कारणात् कस्मांश्चित् कारणात् न जानामि अस्तु वदतु युबि महोदय चीटिङ्ग् अपि कर्तुं शक्नुमः खलु अटि परे इति अपि तत्र अस्ति खलु अटि न भवति यदि ककारः अस्ति तदपि अस्ति भवितुं स्वराः भवितुम् अर्हति एव न तु सन्धि न भवति सत्यं सत्यम् एतद् उदाहरणम् अस्माभिः अत्र गृहीतमस्ति तत्र तु शकारस्य पूर्वम् अट् प्रत्यहारस्य कस्यचित् वर्णः तु कश्चित् वर्णः तु भवेदेव तदपि सत्यं तर्हि अन्ततो गत्वा किं भवति अत्र शकारस्य परे कः वर्णः अत्र अकारः सः अकारः अटि अस्ति वा अस्ति एव तर्हि निमित्तानि अत्र सन्ति सर्वाणि निमित्तानि सन्ति एतस्य सूत्रस्य तस्मात् कारणात् एतस्य सूत्रस्य प्रसक्तिः तेन कार्यं किं विहितम् अत्र छकारस्य आदेशः संहितायां तदपि अस्ति एव संहितायाः अवसरः अन्यत्तरस्यां किं वदति विकल्पेन इत्युक्ते एकस्मिन् पक्षे एतादृशं कार्यं भवेत् अन्यस्मिन् पक्षे किमपि न भवति तर्हि यदि किमपि कार्यं न भवति चेत् किं भवति भगवच् शक्तिः क्षम्यताम् अतः मम प्रश्नः महोदय आदौ एव यदि अस्माभिः एकनिमिषं कार्यं समापयामः पूर्वं तदनन्तरं चर्चां कुर्मः तर्हि एकस्मिन् पक्षे भगवत् शक्तिः अन्यस्मिन् पक्षे किं भवति भगवत् शक्तिः इति अन्यत् रूपं षष्ठोटि अन्यतरस्याम् इत्यनेन तर्हि सूत्रम् अवगतं चेत् एतस्य अत्र लिखामि तर्हि इदानीम्
इदानीं एकवारं भगवत् वाव् इज़ मिसिंग राइट भगवत् शक्तिः आम् आम् स्पष्ट सत्यं सत्यं लेखनावसरे भगवत् शक्तिः या तर्हि वदतु अत्र कः प्रश्नः एतत् स्पष्टं वा प्रक्रिया प्रश्नः वदति लक्ष्मी महोदय आदौ एव यदि अस्माभिः एतस्य स्तोश्चुनाश्चुः सूत्रस्य प्रयोगं कृत्वा आदौ एव अस्माभिः एतत् रूपं भगवत् शक्तिः रूपम् अस्माभिः प्राप्तं किमर्थं जलां स्तोः खरी च एतानि सर्वाणि सूत्राणि किमर्थं प्रयोगं कुत्र क्षम्यताम् एकेनैव वक्तव्यम् आदौ एव भगवत् शक्तिः अस्ति अस्यां दशायां तत्र यदि स्तोश्चुनाश्चुः इत्यस्य सूत्रस्य प्रयोगः प्रयोगं कुर्मः चेत् वयं भगवत् शक्तिः तत्रैव वयं प्राप्नुवन्तः अत्र तत्रैव आदौ एव चतुर्थं सोपानं आम् गन्तुं शक्नुमः आम् इति भवत्याः प्रश्नः खलु आम् अस्तु उत्तमः प्रश्नः तस्य विषये कः प्रतिपादयेत् स्मिता महोदय वदतु प्रश्नः किं महोदय न अवगतवती भवती पृष्टवती अत्र भगवत् शक्तिः इति आरम्भे अवस्था अत्र तकारः अस्ति पदस्य अन्ते तु मध्ये अस्ति सः तर्हि तत्र शकारस्य प्रभावेन किं भवितुम् अर्हति तकारस्य यदि स्तोश्चुनाश्चुः इत्यस्य प्रसक्तिः अत्र भवति चेत् तालव्यशकारस्य पुकारेण तकारस्य च वर्गस्य प्रथमवर्णः चकारः तर्हि अत्र गन्तुं शक्नुमः खलु साक्षात् आरम्भात् सोपानात् साक्षात् चतुर्थं सोपानं गन्तुं शक्नुमः किमर्थं मध्ये एते द्वे सूत्रे आगते इति भवत्याः प्रश्नः महोदयायाः प्रश्नः स्पष्टं वा प्रश्नः तदेव जलां जशान्ते प्रथमं सोपानं किमर्थम् इस् द फादर ऑफ ऑल संधिस् तर्हि स्मिता महोदय महोदय त्रिपादीसूत्रस्य पूर्वं सप्तसप्ताध्यायाः सूत्राणि प्रथमतया वी शुड अप्लाई दैट कुर्यात् किन्तु जलां जश्वन्ते कुत्र अस्ति 8.2.39 स्तोश्चुनाशुः एतस्य सूत्रस्य कः क्रमः एकनिमिषम् अत्र मम पुरतः यत् अस्ति तत्र द्रष्टुम् इच्छामि स्तोश्चुनाश्चुः इत्यस्य फोर्टि इति अस्ति सत्यम् 8.4.4 अत्र लेखनं सुलभं नास्ति अनन्तरं खरीच इत्यस्य 8.4.50 एतादृशं वा षट्चोटि इत्यस्य तु संख्या वयं लिखितवन्तः पूर्वमेव तर्हि किं भवति अत्र अतः प्रथमतया 8.2.39 एव कर्तव्यम् अनन्तरं किमर्थं त्रिपाद्यमस्ति एतानि सर्वाणि सूत्राणि त्रिपाद्यमस्ति त्रिपादीविषयस्य विषये लक्ष्मी महोदय जानाति वा तस्य विषये प्रायः अस्तु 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 तर्हि भवती
यस्मात् आरभ्य अस्माकं कक्षायाम् आगतवती तस्मात् पूर्वमेव पूर्वस्यां कक्षायामेव वयम् एतं विषयं दृष्टवन्तः. तर्हि अत्र वदामि एकवारम्. अष्टाध्यायाः खलु, तत्तु स्पष्टमेव. अष्टाध्यायाः तेषु किं भवति, सप्त अध्यायाः तदधिकम् अष्टाध्यायस्य प्रथमः पादः. एतान् अत्र यानि सूत्राणि सन्ति तानि सर्वाणि आहत्य सपाद सप्ताध्यायी इति एकं विभजनम्. अनन्तरम् अष्टाध्यायस्य द्वितीयः तृतीयः अनन्तरम् अष्टाध्यायस्य चतुर्थः. कति पादानि सन्ति अत्र? कति पादाः? क्षम्यतां, त्रिपादी. एतस्य नाम अस्ति त्रिपादी इति. आहत्य सर्वे अष्टाध्यायाः अत्र भवन्ति खलु, तेषु एतादृशं विभजनं भवति. अष्टाध्यायस्य द्वितीयतृतीयचतुर्थपादस्य एकः विभागः, तस्य नाम त्रिपादी. तं विहाय अष्टाध्यायां यत्किमपि भवति तेषां नाम भवति सपादसप्ताध्यायी इति. एषः प्रमुखविषयः. तत्र किं भवति, एतस्य विभजनस्य मूलकारणं किम् इत्युक्ते, त्रिपाद्याम् एकं सूत्रमस्ति आरम्भे एव, तद्वदति पूर्वत्रासिद्धम् इति. एतं सूत्रं किं वदति, त्रिपाद्यां यत्किमपि सूत्रमस्ति तत् सूत्रं पूर्वं सूत्रं प्रति असिद्धम्. उदाहरणार्थम् अत्रैव द्रक्ष्यामः. अत्र एतत् सूत्रं पूर्वम् आगच्छति खलु, जलां जश्वन्ते इति द्वितीयपादे अस्ति. अष्टाध्यायस्य द्वितीयपादस्य एतत् सूत्रं जलां जश्वन्ते. स्तोश्चुनाश्चुः अष्टाध्यायस्य चतुर्थपादस्य सूत्रम्. एतत् सूत्रं नास्ति इत्येव चिन्तयामः. एतत् सूत्रं नास्ति इत्येव चिन्तयामः. केन सूत्रेण? पूर्वत्रासिद्धम् इत्यनेन परिभाषासूत्रेण एषः प्रभावः. तस्मात् पूर्वत्रासिद्धम् इति कुत्र अस्ति? अत्रैव अस्ति, अष्टाध्यायां त्रिपाद्यामेव अस्ति. कुत्र? आरम्भे एव, द्वितीयपादस्य आरम्भे. प्रथमसूत्रं वा? प्रायः द्वितीय वा प्रथम वा द्वितीय वा न स्मरामि सम्यक्तया, किन्तु अष्टाध्यायस्य द्वितीयपादस्य आरम्भे एव अस्ति एतत् सूत्रं. स्पष्टं? त्रिपाद्यां. तर्हि अस्माभिः किम् अवगन्तव्यम् एतेन, त्रिपाद्यां यदि सूत्राणि सन्ति चेत् तत्र क्रमस्य माहात्म्यम् अस्ति. यत् सूत्रं पूर्वम् आगच्छति तस्य कार्यं पूर्वं भवेदेव. सप्ताध्याय्यां तादृशं नास्ति. यत् सूत्रम् अन्यत् अनन्तरम् आगच्छति तस्य कार्यं भवति. स्पष्टम्? अस्तु. हा, तर्हि अत्र जलां जश्वन्ते कार्यं करोति. तस्य कार्यस्य अनन्तरं पुनरेकवारं कस्य सूत्रस्य प्रसक्तिः इति प्रश्नः उदेति. तस्मिन् समये स्तोश्चुनाश्चुः आगच्छति. तत्रापि पश्यतु, अत्रापि एतत् सूत्रं पूर्वम् आगच्छति, तस्मात् अनन्तरं खरी च. तर्हि एतत् सूत्रं पूर्वं कार्यं करोति, तदनन्तरं खरी च इत्यस्य. तस्मादनन्तरं षष्ठी. द्वात्रिंशत्तमे पुटे यथा दत्तम् अस्ति तथा न करणीयम् इति अहं चिन्तयामि. द्वात्रिंशत्तमे पुटे, तर्हि एकनिमिषम् अग्रे द्रक्ष्यामः. तस्मात् पूर्वं अद्य वयम् एतद् नूतनं सूत्रं पठितं, तस्य विषये कापि शङ्का अस्ति वा? एकवारं तस्य विषयस्य समाप्तिः कुर्मः. षष्ठोटि इति नूतनं सूत्रं, तर्हि अस्माकं पुस्तके एकचत्वारिंशततमे पुटे दत्तमस्ति एतत् सूत्रं. तत्रैव अभ्यासाः अपि सन्ति, तं गृहपाठरूपेण कुर्वन्तु. 3.10 इति
तत् स्पष्टं वा? गृहपाठं किम् अस्ति इत्यस्य विषये कोऽपि सन्देहः? सर्वेषां पुरतः गीताप्रवेशग्रन्थः अस्ति वा न? तत्र एकचत्वारिंशत् छत्वसन्धिः इति परिच्छेदः अस्ति वा? सर्वैः प्राप्तं वा? तत्र एतस्य सूत्रस्य तत्र यानि उदाहरणानि सन्ति तस्य एकवारं पठनं कृत्वा तत्रैव यः अभ्यासः तम् अभ्यासं गृहपाठरूपेण कुर्वन्तु. स्पष्टं वा? हा, तर्हि प्रश्नः कः? कस्मिन् पुटे महोदय? प्रश्नः न महोदय, द्वात्रिंशत्तमे पुटे यथा दत्तम् अस्ति तथा न करणीयम्. अतः द्वात्रिंशत्तमे पुटे उदाहरणं किम् अस्ति तत्र? भगवच्छक्तिः एव तत्रैव. तत्र अस्ति वा उदाहरणं? पृथक्पालाः तत्र द्वात्रिंशत् वा? आम्, सन्धिपुस्तके वा? सन्धिपुस्तके वा, न तु गीताप्रवेशे? न तु गीताप्रवेशे. अस्तु अस्तु, सन्धिपुस्तके तु कस्य पुटस्य क्रमः कः इत्यत्र क्लेशः भवति. व्यञ्जनसन्धिः तस्य स्तुत्वसन्धिविषये वा? तत्र उदाहरणानि स्तुत्वमध्ये वा? श्रुत्वमध्ये श्रुत्वसन्धिविषये तत्र भगवच्छक्तिः द्वितीय द्वितीय उदाहरणं वा? उदाहरणम् अस्ति भगवच्छक्तिः उदाहरणं. हा, अस्ति वा अत्र? अस्ति खलु. हा, तत्र भगवच्छक्तिः. आम्, तत्र को प्रश्नः? कः प्रश्नः तत्र? तथा न करणीयं. तथा न करणीयं, सत्यं सत्यं, तथा भवितुं नार्हति. व्यञ्जनसन्धिः चाप्टर् एट् द वेरि बिगिनिङ्ग् चत्वसन्धिः रोमन्स् लोवर् केस् टु their first example bhagavat shakti hi tatha na karaniyam itukte ki mohdya they have shortened it right no you only explained it no I know but they have skipped the sandhi antime tari kim bhavati atra etat udaharanam shutva sandhe nasti kalu bhagavat shakti hi ityatra takarasya sthane chakarah sakshat na bhavati tasmat karanat etat udaharanam सम्यक् नास्ति. तस्मात् पूर्वं जलां जश्वन्ते स्तोहोश्चुनाश्चुः एतयोः सूत्रयोः कार्यं भवेदेव, तदनन्तरं चकारः. तर्हि सन्धिपुस्तके बहवः अभ्यासं तादृशमेव भवति, अन्तिमरूपमेव ते वदन्ति. हा हा, तस्य तस्य तथा द्रक्ष्यामः चेत् किमपि क्लेशः न भवति. प्रायः इत्यत्रापि पश्यन्तु, एतस्मिन् पुस्तके अपि सूत्राणि तु पुटस्य अधः एव लिखितानि फुट्नोट् माध्यमेन रूपेण, न तु मुख्यपाठ्यक्रमरूपेण खलु. अस्माकं पठनं इदानीं कथं भवति? सूत्रानुगुणं सन्धिविषयस्य अवगमनं, सः एव अस्माकं मुख्यविषयः. तस्मात् कारणात् अस्माकं प्रक्रिया भिन्ना भवति. अत्र यदि कोऽपि श्रुत्वसन्धेः एव अर्थः कः, तस्य व्यवहारे किमर्थं उपयोगः भवति इत्यस्य एव ज्ञानम् इच्छति चेत् तत्र कोऽपि क्लेशः नास्ति. किन्तु शास्त्रोक्तपद्धत्या सूत्रानुगुणं भगवत्शक्तिः इत्यस्य परिवर्तनं यथा वयं दृष्टवन्तः तथैव फलितरूपं समानमेव. तर्हि अत्र भगवच्छक्तिः इत्यपि अन्यत् विकल्पं भवितुम् अर्हति. तस्य विषये अपि सन्धिपुस्तके किमपि उक्तं नास्ति, परन्तु भवन्तः सर्वम् अवगतवन्तः इति मन्ये. स्पष्टं वा? आम् महोदय. महोदय, छत्वसन्धि मध्ये एकमेव सूत्रं वा? छत्वसन्धि मध्ये एकमेव सूत्रम्. आम्,
छत्वसन्धि विषये एकमेव सूत्रमस्ति, अन्यत् अस्ति चेत् दृष्ट्वा आगामिकक्षायां द्रक्ष्यामः पुनरेकवारं, परन्तु मम चिन्तनं तु एकमेव सूत्रम्। सूत्रमपि सुलभमेव, षच्छोटि इति। स्थगयामः अत्र। केऽपि अन्ये प्रश्नाः? सार्धपञ्चवादनम् अभवत्, अस्माकं समयः जातः। तर्हि एतेन माध्यमेन पठनं सम्यक्तया भवितुम् अर्हति इति मन्ये, भवतां किम् अभिप्रायः? महोदय, शनिवासरे भवितुम् अर्हति वा कक्षा? शनिवासरे वा? कस्मिन् समये? अस्माकं कक्षायाः समये एव। कक्षायाः समये एव सपादत्रिवादने। अन्य एषः समयः सुकरः नास्ति वा रविवासरस्य? सर्वदा न जान। अनन्तरं किमपि क्लेशः भवेत् इति वा? तर्हि तदानीमेव द्रक्ष्यामः। महोदय, CDC has recommended cancelling events with 50 or more people for the next 8 weeks, महोदय। अस्मिन् वर्षे चिन्मय मशीन् तु न भवितुम् अर्हति। सत्यं सत्यं। तर्हि एषः समयः यदि इदानीं तस्य विषये क्लेशः नास्ति चेत् रविवासरे एव मिलामः इति मम सूचना। यदि क्लेशः नास्ति चेत् अनन्तरं यथा द्रक्ष्यामः, यथा यत्किमपि भवति तदनुसारं किं वा भेद भिन्न भिन्नता भवेत् इति। तर्हि किं कुर्मः, प्रार्थनां कुर्मः, अन्तिमा प्रार्थनानन्तरं चर्चां कुर्मः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। हरिः ओं श्रीगुरुभ्यो नमः। हरिः ओम्। So, if this time is okay at the moment, I would request to continue unless someone has a conflict right away. As the situation evolves and once we resume other classes, you know, and once we get into planning our weekends, then we can revisit this. Is that okay with everyone, or does is someone have conflict at the moment? Smita Mahodaya, is Mahodaya, the conflict? Can you please stop the recording, so then we can... Tadapi samyak asti. Stop recording.